गजनाथाश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते।